ब्रह्मजज्ञानं प्रथमं पुरस्तात् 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 द्विसीमतत्सुरुचो वेन आवह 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 ब्रह्मजज्ञानं प्रथमं पुरस्तात् द्विसीमतत्सुरुचो वेन आवह ब्रह्मजज्ञानं प्रथमं पुरस्तात् द्विसीमतत्सुरुचो वेन आवह सबुद्धिजा उपमा अस्य विष्टा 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 सतश्च योनिमसतश्च विवस् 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 तन्मे मन शिवसङ्कल्पमस्तु सबुद्धिजा उपमा अस्य विष्टा सतश्च योनिमसतश्च विवस् तन्मे मन शिवसङ्कल्पमस्तु सबुद्धिजा उपमा अस्य विष्टा सतश्च योनिमसतश्च विवस् तन्मे मन शिवसङ्कल्पमस्तु यप्राणतो निमिषतो महित्वैकयिद्राजा जगतो बभूव यप्राणतो निमिषतो महित्वै यप्राणतो निमिषतो महित्वै यप्राणतो निमिषतो महित्वै यप्राणतो निमिषतो महित्वै यप्राणतो निमिषतो महित्वैकयिद्राजा जगतो बभूव कयिद्राजा जगतो बभूव कयिद्राजा जगतो बभूव कयिद्राजा जगतो बभूव यप्राणतो निमिषतो महित्वैकयिद्राजा जगतो बभूव य ईशे अस्य द्विपदश्चतुष्पद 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 कस्मै देवाय हविषा विधेम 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 तन्मे मन शिवसङ्कल्पमस्तु य ईशे अस्य द्विपदश्चतुष्पद कस्मै देवाय हविषा विधेम तन्मे मन शिवसङ्कल्पमस्तु य ईशे अस्य द्विपदश्चतुष्पद कस्मै देवाय हविषा विधेम तन्मे मन शिवसङ्कल्पमस्तु य आत्मदा बलदा यस्य विश्व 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 उपासते प्रसिषं यस्य देवाः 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 य आत्मदा बलदा यस्य विश्व उपासते प्रसिषं यस्य देवाः य आत्मदा बलदा यस्य विश्व उपासते प्रसिषं यस्य देवाः
यस्य छायामृतम् यस्य मृत्युः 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 कस्मै देवाय हविषा विधेम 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 यस्य छायामृतम् यस्य मृत्युः कस्मै देवाय हविषा विधेम यस्य छायामृतम् यस्य मृत्युः कस्मै देवाय हविषा विधेम तन्मे मन शिवसङ्कल्पमस्तु यो रुद्रो अग्नौ यो अप्सुयवोषधीषु यो रुद्रो विश्वा भुवन विवेश तस्मै रुद्राय नमो अस्तु तन्मे मन शिवसङ्कल्पमस्तु गन्धद्वारान्दुराधर्षां नित्यपुष्टां करीषिणीं ईश्वरीगुं सर्वभूतानान्ता मिहोपक्वये सृजन्तन्मे मन शिवसङ्कल्पमस्तु नमकञ्चमकञ्चैव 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 पुरुषसूक्तं च यद्विदुः पुरुषसूक्तं च यद्विदुः पुरुषसूक्तं च यद्विदुः नमकञ्चमकञ्चैव पुरुषसूक्तं च यद्विदुः महादेवं च तत्तुल्यं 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 तन्मे मन शिवसङ्कल्पमस्तु य इदगुं शिवसङ्कल्पगुं य इदगुं शिवसङ्कल्पगुं य इदगुं शिवसङ्कल्पगुं सदा ध्यायन्ति ब्राह्मणा सदा ध्यायन्ति ब्राह्मणा सदा ध्यायन्ति ब्राह्मणा य इदगुं शिवसङ्कल्पगुं सदा ध्यायन्ति ब्राह्मणा ते परं मोक्षं गमिष्यन्ति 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 तन्मे मन शिवसङ्कल्पमस्तु ॐ नमो भगवते रुद्राय शिवसङ्कल्पगुं हृदयाय नमः।